अथ षष्ठोऽध्यायः प्रथमः पादः एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य नन्द्राः संयोगादयः पूर्वोऽभ्यासः उभे अभ्यस्तम् जक्षित्यादयः षट् तुजादीनां दीर्घोऽभ्यासस्य लिटिधातोरनभ्यासस्य संयङोः श्लौ चङि दाश्वान्साह्वान्मीढ्वांश्च शङः सम्प्रसारणम् पुत्रवत्योस्तत्पुरुषे बन्धुनि बहुव्रीहौ वचिस्वपि यजादीनाङ्किति ग्रहिज्या वै व्यधिवष्टि विचति वृश्चति पृच्छति भृज्यतीनाङ्गिति च लिट्यभ्यासस्योभयेषाम् स्वापेश्चङि स्वपिस्यमि व्येयाञ्यङि न वशः चायः के स्फायस्फीनिष्ठायाम् स्त्यः प्रपूर्वस्य द्रवमूर्तिस्पर्शयोश्यः प्रतेश्च विभाषाभ्यवपूर्वस्य श्रुतम् पाके प्यायः पी लिड्यङोश्च विभाषाश्वेः नौ च संश्चङोः ह्वः सम्प्रसारणम् अभ्यस्तस्य च बहुलम् छन्दसि चायः के अपस्पृधेथा मानृचुरानृहुश्चिच्युषेतित्याजः श्राताश्रितमाशीः आशीर्ताः न सम्प्रसारणे सम्प्रसारणम् लिटिवयो यः वश्चास्यान्यतरस्याङ्किते वेयः ल्यपि च ज्यश्च व्यश्च विभाषापरेः आदे च उपदेशेशिते नव्यो लिटि स्फुरति स्फुलत्योर्घञि क्रीङ्जीनाण्णौ सिध्यतेरपारलौकिके मीनाति मिनोति दीङाल्यपि च विभाषालीयतेः खिदेश्छन्दसि अपगुरोणमुलि चिस्फुरोर्णौ प्रजने वीयतेः बिभेतेर्हेतुभये नित्यम् स्मयतेः सृजिदृशोर्झल्यमकिते अनुदात्तस्य च रुधुपदस्यान्यतरस्याम् शीर्षंश्छन्दसि ये च तद्धिते अचिशीर्षः पद्दन्नो मास्रन्निषसन्यूषम् दोषम् यकञ्छकन्नुदन्नासैच्छस्प्रभृतिषु धात्वादेशः सः नो नः लोपो व्योर्वलि वेरपृक्तस्य हल्न्याभ्यो दीर्घात्सुतिस्य पृक्तम् हल एङ्हस्वात्सम्बुद्धेः शेश्छन्दसि बहुलम् ह्रस्वस्य पिति कृति तुक् संहितायाम् छे च आङ्माङोश्च दीर्घात् पदान्ताद्वा इको यणचि एचोयवाजावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्त्यार्थे क्रय्यस्तदर्थे
छंदसे एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्योट्सु आटश्च उपसर्गादृतिधातौ वासुप्यापि शलेः औतोंशसोः एङि पररूपम् ओमाङ्गोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडितेडाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वा छन्दसि अमि पूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च ऋत उत ख्यत्यात्परस्य अतोरोरप्लुतादप्लुते हसि च प्रकृत्यान्तः पादमव्यपरे अव्यादवद्यादवक्रमुरव्रतायामवन्त्ववस्युषु च यजुष्युरः आपो जुषाणो वृष्णो वर्षिष्ठे अम्बेऽम्बालेऽम्बिके पूर्वे अङ्ग इत्यादौ च अनुदात्ते च कुधपरे अवपथासि च सर्वत्र विभाषागोः अवङ्स्फोटायनस्य इन्द्रे च प्लुतप्रगृह्या अचि नित्यम् आङोऽनुनासिकश्छन्दसि इकोसवर्णे चाकल्यस्य ह्रस्वश्च ऋत्यकः अप्लुदवदुपस्थिते ई चाक्रवर्मणस्य दिव उत एतत्तदोऽस्सुलोपोकोरनैः समासे हलि स्यच्छन्दसि बहुलम् सोचिलोपे चेत्पादपूरणम् सुट्कात्पूर्वः अडभ्यासव्यवायेऽपि सम्पर्युपेभ्यः करोतौ भूषणे समवाये च उपात्प्रतियत्नवैकृतवाक्याध्याहारेषु च किरतौ लवने हिंसायाम् प्रतेश्च अपाच्चतुष्पाच्छकुनिष्वालेखने कुस्तुम्बुरूणि जातिः अपरस्पराः क्रियासातत्ये गोष्पदम् सेविता सेवितप्रमाणेषु आस्पदम् प्रतिष्ठायाम् आश्चर्यमनित्ये वर्चस्केऽवस्करः अपस्करोरथाङ्गम् विष्किरः शकुनौ वा ह्रस्वाच्चन्द्रोत्तरपदे मन्त्रे प्रतिष्कषश्च कषेः प्रस्कण्वहरिश्चन्द्रावृषी मस्करमस्करिणौ वेणुपरिव्राजकयोः कास्तीराजस्तुन्दे नगरे कारस्करो वृक्षः पारस्करप्रभृतीनि च संज्ञायाम् अनुदात्तम् पदमेकवर्जम् कर्षात्वतो घयोऽन्त उदात्तः उञ्छादीनाम् च अनुदात्तस्य च यत्रोदात्तलोपः धातोः चितः
तद्धितस्य कितः तिसृभ्यो जसः चतुरशसि सावेका चतृतीयादिर्विभक्तिः अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे अञ्चेच्छन्दस्य सर्वनामस्थानम् ऊडिदम् पदाद्यपुम्रैद्युभ्यः अष्टनो दीर्घात् शतुरनुमो नद्यजादि उदात्तयणो हल्पूर्वात् नोऽङ्धात्वोः ह्रस्वनुड्भ्याम् मतुप नामन्यतरस्याम् न्याश्छन्दसि बहुलम् षट्त्रिचतुर्भ्यो हलादिः झल्युपोत्तमम् विभाषाभाषायाम् नगोष्वंसाववर्णराडङ्कृङ्कृद्भ्यः दिवो झल् नृचान्यतरस्याम् तित्स्वरितम् तास्यनुदात्तेऽङिददुपदेशाल्लसार्वधातुकमनुदात्तमन्विङोः आदिस्सि चोऽन्यतरस्याम् स्वपादिहिंसामच्यनिटे अभ्यस्तानामादिः अनुदात्ते च सर्वस्य सुपे भीह्रीभ्रुः मदजनधनदरिद्रा जागराम् प्रत्ययात् पूर्वम् पिते लिते आदिर्नमूल्यन्यतरस्याम् अचः कर्त्रयके थलि च सेटेडन्तो वा ञिनित्यादिर्नित्यम् आमन्त्रितस्य च पथिमथो सर्वनामस्थाने अन्तश्च तवै युगपत् क्षयो निवासे जयः करणम् वृषादीनाम् च संज्ञायामुपमानम् निष्ठा च द्व्यजनात् शुष्कधृष्टौ आशितः कर्ता रिक्ते विभाषा जुष्टार्पिते च छन्दसि नित्यम् मन्त्रे युष्मदस्मदोर्ङसि ङयि च यतो नावः ईडबन्दवृषम् सदुहाम्न्यतः विभाषावेण्विन्धानयोः त्यागरागहासकुहश्वठक्रथानाम् उपोत्तमम् रिते चङ्यन्यतरस्याम् मतोः पूर्वमात्संज्ञायाम् स्त्रियाम् अन्तोवत्याः ईवत्याः चौ समासस्य एकाचश्चायोल्यपि च ये च क्षय्यजय्यावकः सवर्णे अवपथा हिंसायामनुदात्तस्य विभाषा क्षय ईवत्या स्त्रीणि इति प्रथमः पादः